ಶ್ರುತಿಸ್ಮೃತಿ ಪುರಾಣಾನಾಂ ಆಲಯಂ ಕರುಣಾಲಯಂ ನಮಾಮಿ ಭಗವತ್ಪಾದ ಶಂಕರಂ ಲೋಕಶಂಕರಂ. ಅಪಾರ ಕರುಣಾ ಸಿಂಧುಂ ಜ್ಞಾನದಂ ಶಾಂತರೂಪಿಣಂ ಶ್ರೀಚಂದ್ರಶೇಖರ ಗುರುಂ ಪ್ರಣಮಾಮಿ ಮುದಾನ್ವಹಂ. चक्षुषः पिता मनसारिधीरो घृतमेने अजनन्नम् नामाने यदेदन्ता अदादृहन्त पूर्व आदिद्या वा पृथिवी अप्रथेताम् विश्वकर्मा विमाना आद्विहाया धाता विधाता पारमोदसन्द्रक तेषामिष्टानि समिषामादन्ति यत्रा सप्तर्षीन् पर एकामाहुः यो नः पिता जानिता यो विधाता धामा निवेद भुवानानि विश्वा यो देवानान्नामधा एका एव तज्ञासम् प्रश्नम् भुवानायन्त्यन्या तद्रवीणग्गासमस्मार्षायः पूर्वे गरितारो न भूना असूर्ते सूर्ते रजासि निषत्ये ये भूतानि समकृण्वन्निमानि परो दिवा परयेना पृथिव्या परो देवेभिरसूरैर्यदस्ति कग्गस्विद्गर्भम् प्रथमम् दध्रापो यत्र देवाः समपश्यन्त पूर्वे तमिद्गर्भम् प्रथमम् दध्रापो यत्र देवाः समगच्छन्त विश्वे अजस्य नाभा अध्येकमर्पितम् यस्मिन् विश्वानि भुवानानि तस्थुः न तम् वेदाथय इमा गजानान्यद्युष्माकमन्तारम् बभूव निहारेण प्रावृता जल्प्या च सुसृपा उक्थशासश्चरन्ति विश्वकर्मा ह्यजनिष्टदेव आदिद्गन्धर्वो अभवद्वितीयाः तृतीयः पिता जालितौषाधीनामपाङ्गर्भम् व्यदधात् पुरुत्रा आशुशिशानो वृषभो न भीमो घानाघनः क्षोभानश्चर्षणीनाम् सङ्क्रन्दानो निमिष एकवीरः शतज्ञसेना अजयत्साकमिन्द्राः सङ्क्रन्दानेन निमिषेण जिष्णुना युत्कारेण दुश्च्यवनेन धृष्णुना तदिन्द्रेण जयदत्साहध्वैयुधो नर इषो हस्तेन वृष्णा षडीषो हस्तैस्तनेशङ्गिभिर्वशी सग्गस्रष्टा स युधीन्द्रो गणेन सग्गासृष्टजित्सोमपाबाहुषद्युगृधन् वा प्रदेहिताभिरस्ता प्रहस्पते परीदीयार्थेन रक्षोहामित्राम् अपवाधामानः प्रभञ्जन् सेनाः प्रमृणो युधाडयन्नस्माकामेध्यवितारथानाम् बलविज्ञायस्थवीरः प्रवीरः सहस्वान् बाजी सहामान उग्रः अभिवीरो अभिसत्त्वा सहोजागैत्रामिन्द्ररथमातिष्ठ गोविद गोत्रभिदम् गोविदम् वज्राबाहुञ्जयन्तमज्म प्रमृणन्तमोजासा इमग्गास जाता अनोवीरयध्वमिन्द्रज्ञासखायो अनुसग्गाराभध्वम् अभिगोत्राणि सहसागाः मानोदयो वीरः शतमन्युरिन्द्राः दुश्यवनः प्रोतनाशाळा युद्धोऽस्माकग्गासेना अवतु प्रयुत्सु
इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमाः देवसेनानामभिभञ्जतीनाम् जयन्तीनाम् मरुतो यन्त्वग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञा आदित्यानाम् मरुताज्ञा शर्धा उग्रम् महामानसाम् भुवनस्य वानाम् घोषो देवानाम् जयातामुदस्तात्।